हरिः ॐ हरिः ॐ। शुक्लाम्बरधरं विष्णुं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्याः पारिषद्याः परशतं पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे पराशरात्मजं वन्दे शुकतातं तपोनिधिं शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः वासिष्ठाय नमो नमः। अविकाराय शुद्धाय अविकाराय शुद्धाय नित्याय परमात्मने नित्याय परमात्मने सदैकरूपरूपाय सदैकरूपरूपाय विष्णवे सर्वजिष्णवे विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत पुनरेवाभ्यभाषत। श्रीयुधिष्ठिर उवाच श्रीयुधिष्ठिर उवाच
किमेकं दैवतं लोके किमेकं दैवतं लोके किं वाप्येकं परायणम् किं वाप्येकं परायणम् स्तुवन्तः कमर्चन्तः स्तुवन्तः कमर्चन्तः प्राप्नुयुर्मानवाः शुभम् प्राप्नुयुर्मानवाः शुभम् को धर्मः सर्वधर्माणां को धर्मः सर्वधर्माणां भवतः परमो मतः भवतः परमो मतः किं जपन्मुच्यते जन्तुर् किं जपन्मुच्यते जन्तुर् जन्म संसारबन्धनात् जन्म संसारबन्धनात्। श्रीभीष्म उवाच श्रीभीष्म उवाच जगत्प्रभुं देवदेवं जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमम् अनन्तं पुरुषोत्तमम् स्तुवन्नाम सहस्रेण स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः पुरुषः सततोत्थितः तमेव चार्चयन्नित्यम् तमेव चार्चयन्नित्यम् भक्त्या पुरुषमव्ययम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यंश्च ध्यायन् स्तुवन्नमस्यंश्च यजमानस्तमेव च यजमानस्तमेव च अनादिनिधनं विष्णुम् अनादिनिधनं विष्णुम् सर्वलोकमहेश्वरम् सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन्नित्यम् लोकाध्यक्षं स्तुवन्नित्यम् सर्वदुःखातिगो भवेत् सर्वदुःखातिगो भवेत् ब्रह्मण्यं सर्वधर्मज्ञं ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम् लोकानां कीर्तिवर्धनम् लोकनाथं महद्भूतम् लोकनाथं महद्भूतम् सर्वभूतभवोद्भवम् सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा स्तवैरर्चेन्नरः सदा परमं यो महत्तेजः परमं यो महत्तेजः परमं यो महत्तपः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यो महद्ब्रह्म परमं यः परायणम् परमं यः परायणम्
पवित्राणां पवित्रं यो पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् मङ्गलानां च मङ्गलम् दैवतं देवतानां च दैवतं देवतानां च भूतानां यो व्ययः भूतानां यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतांशूद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामाहृदयं तस्य शान्त्यर्थे विनियुज्यते विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्री विष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य अस्य श्री विष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः
अनुष्टुप् छन्दः। श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता। श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता। अमृतांशूद्भवो भानुरिति बीजम्। अमृतांशूद्भवो भानुरिति बीजम्। देवकीनन्दनस्रष्टेति शक्तिः। देवकीनन्दनस्रष्टेति शक्तिः। उद्भवः क्षोभणो देव इति परमो मन्त्रः। उद्भवः क्षोभणो देव इति परमो मन्त्रः। शङ्खभृन्नन्दकी चक्रीति कीलकम्। शङ्खभृन्नन्दकी चक्रीति कीलकम्। शार्ङ्गधन्वा गदाधर इत्यस्त्रम्। शार्ङ्गधन्वा गदाधर इत्यस्त्रम्। रथाङ्गपाणिरक्षोभ्य इति नेत्रम्। रथाङ्गपाणिरक्षोभ्य इति नेत्रम्। त्रिसामा सामगः सामेति कवचम्। त्रिसामा सामगः सामेति कवचम्। आनन्दं परब्रह्मेति योनिः। आनन्दं परब्रह्मेति योनिः। ऋतुः सुदर्शनः काल इति दिग्बन्धः। ऋतुः सुदर्शनः काल इति दिग्बन्धः। श्रीविश्वरूप इति ध्यानम्। श्रीविश्वरूप इति ध्यानम्। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगः। श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगः। ध्यानम् ध्यानम्। क्षीरोदन्वत्प्रदेशे क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत् शुचिमणिविलसत् सैकतेर्मौक्तिकानां सैकतेर्मौक्तिकानां मालाक्लुप्तासनस्थस्फटिकमणिनिभैर् मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः मौक्तिकैर्मण्डिताङ्गः। मुक्तपीयूषवर्षैः मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरि आनन्दीनः पुनीयादरि नलिनगदा नलिनगदा शङ्खपाणिर्मुकुन्दः शङ्खपाणिर्मुकुन्दः। भूः पादौ यस्य नाभिर्
वियदसुरनिलस् चन्द्रसूर्यौ च नेत्रे कर्णावासाः शिरोध्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानां आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं
सहारवक्षस्थलशोभिकौस्तुभम् नमामि विष्णुं शिरसा चतुर्भुजम् नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये हरिः ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूतभावनः पूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोमरप्रभुः विश्वकर्मा
विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः स्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो अग्राह्यः शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः लोहिताक्षप्रतर्दनः प्रभूतस्त्रिककुब्धाम प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् पवित्रं मङ्गलं परम् ईशानप्राणदप्राणो ईशानप्राणदप्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः मेधावी विक्रमक्रमः अनुत्तमो दुराधर्षक् अनुत्तमो दुराधर्षक् कृतज्ञः कृतिरात्मवान् कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म सुरेशः शरणं शर्म विश्वरेता प्रजाभवः विश्वरेता प्रजाभवः अहः संवत्सरो व्यालः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा वृषाकपिरमेयात्मा सर्वयोगविनिसृतः सर्वयोगविनिसृतः वसुर्वसुमनाः सत्यस् वसुर्वसुमनाः सत्यस् समात्मा संमितः समः समात्मा संमितः समः अमोघः पुण्डरीकाक्षो अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर् रुद्रो बहुशिरा बभ्रुर् विश्वयोनिःशुचिश्रवाः विश्वयोनिःशुचिश्रवाः अमृतशाश्वतस्थाणुर् अमृतशाश्वतस्थाणुर् वरारोहो महातपाः वरारोहो महातपाः सर्वगः सर्वविद्भानुर् सर्वगः सर्वविद्भानुर् विश्वक्सेनो जनार्दनः विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः
धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनप्रांशुर् अमोघः शुचिरूर्जितः अतीन्द्रः संग्रहः धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वधृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान्
न्यायो नेता समीरणः न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः संवृतः संप्रमर्दनः अहः संवर्तको वह्निर् अहः संवर्तको वह्निर् अनिलो धरणीधरः अनिलो धरणीधरः सुप्रसादप्रसन्नात्मा सुप्रसादप्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः विश्वधृग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर् सत्कर्ता सत्कृतः साधुर् जन्नुर्नारायणो नरः जन्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर् वृषाही वृषभो विष्णुर् वृषपर्वा वृषोदरः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपश् नैकरूपो बृहद्रूपश् शिपिविष्टप्रकाशनः शिपिविष्टप्रकाशनः ओजस्तेजोद्युतिधरः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रस् रुद्धस्पष्टाक्षरो मन्त्रस् चन्द्रांशुर्भास्करद्युतिः चन्द्रांशुर्भास्करद्युतिः अमृतांशूद्भवो भानुः अमृतांशूद्भवो भानुः शशबिन्दुः सुरेश्वरः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः औषधं जगतः सेतुः सत्यधर्मपराक्रमः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः भूतभव्यभवन्नाथः पवनः पावनो नलः पवनः पावनो नलः कामः कामकृत्कान्तक् कामः कामकृत्कान्तक् कामः कामप्रदः प्रभुः कामः कामप्रदः प्रभुः
युगादिकृद्युगावर्तो युगादिकृद्युगावर्तो नैकमायो महाशनः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् सहस्रजिदनन्तजित् इष्टो विशिष्टशिष्टेष्टस् इष्टो विशिष्टशिष्टेष्टस् शिखण्डी नहुषो वृषः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमत्तप्रतिष्ठितः अपां निधिरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वरदो वायुवाहनः वासुदेवो बृहद्भानुर् वासुदेवो बृहद्भानुर् आदिदेवः पुरन्दरः आदिदेवः पुरन्दरः अशोकस्तारणस्तारश् अशोकस्तारणस्तारश् शूरः शौरिर्जनेश्वरः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् पद्मगर्भः शरीरभृत् महर्धिर्रुद्धो वृद्धात्मा महर्धिर्रुद्धो वृद्धात्मा महाक्षो गरुडध्वजः महाक्षो गरुडध्वजः अतुलः शरभो भीमस् अतुलः शरभो भीमस् समयज्ञो हविर्हरिः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः हेतुर्दामोदरः सहः महीधरो महाभागो महीधरो महाभागो वेगवानमिताशनः वेगवानमिताशनः उद्भवः क्षोभणो देवस् उद्भवः क्षोभणो देवस् श्रीगर्भः परमेश्वरः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता
करणं कारणं कर्ता विकर्ता गहनो गुहः विकर्ता गहनो गुहः व्यवसायो व्यवस्थानस् व्यवसायो व्यवस्थानस् संस्थानस्थानदो ध्रुवः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टस् परर्धिः परमस्पष्टस् तुष्टः पुष्टः शुभे क्षणः तुष्टः पुष्टः शुभे क्षणः रामो विरामो विरतो रामो विरामो विरतो मार्गो नेयो नयो नयः मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषप्राणः वैकुण्ठः पुरुषप्राणः प्राणदः प्रणवः पृथुः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनकालः ऋतुः सुदर्शनकालः परमेष्ठी परिग्रहः परमेष्ठी परिग्रहः उग्रसंवत्सरो दक्षो उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो अर्थोऽनर्थो महाकोशो महाभोगो महाधनः महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर् अनिर्विण्णस्थविष्ठो भूर् धर्मयूपो महामखः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः क्षमः क्षामः समीहनः यज्ञ इज्यो महेज्यश्च यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सतां गतिः क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधो मनोहरो जितक्रोधो वीरबाहुर्विदारणः वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी स्वापनः स्ववशो व्यापी
नैकात्मानैककर्मकृत् नैकात्मानैककर्मकृत् वत्सरो वत्सलो वत्सी वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः रत्नगर्भो धनेश्वरः धर्मकृद्धर्मी धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुर् विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्तस् सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोमः पुरुजित् पुरुषत्तमः विनयो जयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दस् सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दस् सुषेणः कनकाङ्गदी गुह्यो गभीरो गुप्तश्चक्रगदाधरः वेधास्वाङ्गोजितकृष्णो
दृढः सङ्कर्षणोच्युतः दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः पुष्कराक्षो महामनाः भगवान् भगहानन्दी भगवान् भगहानन्दी वनमाली हलायुधः वनमाली हलायुधः आदित्यो ज्योतिरादित्यस् आदित्यो ज्योतिरादित्यस् सहिष्णुर्गतिसत्तमः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर् सुधन्वाखण्डपरशुर् दारुणो द्रविणप्रदः दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासो दिवस्पृक्सर्वदृग्व्यासो वाचस्पतिरयो निजः वाचस्पतिरयो निजः त्रिसामासामघः साम त्रिसामासामघः साम निर्वाणं भेषजं भिषक् निर्वाणं भेषजं भिषक् संन्यासकृच्छमः शान्तो संन्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणम् निष्ठा शान्तिः परायणम् शुभांगः शान्तिदः स्रष्टा शुभांगः शान्तिदः स्रष्टा कुमुदः कुवलेशयः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः श्रीपतिः श्रीमतां वरः श्रीधः श्रीशः श्रीनिवासः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीनिधिः श्रीविभावनः श्रीधर श्रीकर श्रेयस् श्रीधर श्रीकर श्रेयस् श्रीमाल्लोकत्रयाश्रयः श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गः शतानन्दो स्वक्षस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्नसंशयः सत्कीर्तिश्चिन्नसंशयः उदीर्णः सर्वतश्चक्षुर् उदीर्णः सर्वतश्चक्षुर् अनीशः शाश्वतस्थिरः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर् भूषयो भूषणो भूतिर् विशोकः शोकनाशनः विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः
विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः प्रद्युम्नोमितविक्रमः कालनेमिनिहावीरस् कालनेमिनिहावीरस् शौरिः शूरजनेश्वरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः केशवः केशिहा हरिः कामदेवः कामपालः कामदेवः कामपालः कामी कान्तकृतागमः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर् अनिर्देश्य वपुर्विष्णुर् वीरोऽनन्तो धनञ्जयः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महाक्रमो महाकर्मा महातेजा महोरगः महातेजा महोरगः महाक्रतुर्महायज्वा महाक्रतुर्महायज्वा महायज्ञो महाहविः महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुप्रदो वासुदेवो वसुर्वसुमनाहविः वसुर्वसुमनाहविः सद्गतिः सत्कृतिः सत्ता सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठस् शूरसेनो यदुश्रेष्ठस् सन्निवासः सुयामुनः सन्निवासः सुयामुनः भूतावासो वासुदेवस् भूतावासो वासुदेवस् सर्वासु निलयो नलः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर् दीप्तमूर्तिरमूर्तिमान् दीप्तमूर्तिरमूर्तिमान्
अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः शतमूर्तिः शताननः एकोनैकः सवक्कः किम् एकोनैकः सवक्कः किम् यत्तत् पदमनुत्तमम् यत्तत् पदमनुत्तमम् लोकबन्धुर्लोकनाथो लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो वीरः विषमः शून्यो घृताशीरचलश्चलः घृताशीरचलश्चलः अमानीमानदो मान्यो अमानीमानदो मान्यो लोकस्वामी त्रिलोकधृक् लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यस् सुमेधा मेधजो धन्यस् सत्यमेधाधराधरः सत्यमेधाधराधरः तेजोवृषोद्युतिधरस् तेजोवृषोद्युतिधरस् सर्वशस्त्रभृतां वरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः नैकशृङ्गो गदाग्रजः चतुर्व्यूहश्चतुर्गतिः चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुरात्मा चतुर्भावस् चतुर्वेदविदेकपात् चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिह दुरावासो दुरारिह शुभांगो लोकसारंगस् शुभांगो लोकसारंगस् सुतन्तुस्तन्तुवर्धनः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गी अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः सर्ववागीश्वरेश्वरः
महाह्रदो महागर्तो महाह्रदो महागर्तो महाभूतो महानिधिः महाभूतो महानिधिः कुमुदकुन्दरकुन्दः कुमुदकुन्दरकुन्दः पर्जन्यपावनो नीलः पर्जन्यपावनो नीलः अमृताशोऽमृतवपुः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरोऽश्वत्थः न्यग्रोधोदुम्बरोऽश्वत्थः चाणूरान्ध्रनिषूदनः चाणूरान्ध्रनिषूदनः सहस्रार्चिः सप्तजिह्वः सहस्रार्चिः सप्तजिह्वः सप्तैधा सप्तवाहनः सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्त्यो अमूर्तिरनघोचिन्त्यो भयकृत् भयनाशनः भयकृत् भयनाशनः अणुर्बृहत्कृशस्थूलो अणुर्बृहत्कृशस्थूलो गुणभृन्निर्गुणो महान् गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्यः अधृतस्वधृतस्वास्यः प्राग्वंशो वंशवर्धनः प्राग्वंशो वंशवर्धनः भारभृत् कथितो योगी भारभृत् कथितो योगी योगीशः सर्वकामदः योगीशः सर्वकामदः आश्रमश्रमणः क्षामस् आश्रमश्रमणः क्षामस् सुपर्णो वायुवाहनः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः दण्डो दमयिता दमः अपराजितः सर्वसहो अपराजितः सर्वसहो नियन्ता नियमो यमः नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः सत्यधर्मपरायणः अभिप्रायप्रियार्होर्हः अभिप्रायप्रियार्होर्हः प्रियकृत् प्रीतिवर्धनः प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिस् विहाय सगतिर्ज्योतिस् सुरुचिर्हुतभुग्विभुः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः रविर्विरोचनः सूर्यः सविता रविलोचनः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः सुखदो नैकजोऽग्रजः
अनिर्विण्णः सदामर्षि अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः लोकाधिष्ठानमद्भुतः सनातनतमक् सनातनतमक् कपिलः कपिरव्ययः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुग् स्वस्ति दक्षिणः स्वस्तिभुग् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्री अरौद्रकुण्डली चक्री विक्रम्यूर्जितशासनः विक्रम्यूर्जितशासनः शब्दातिगः शब्दसहः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः शिशिरः शर्वरीकरः अक्रूरप्पेशलो दक्षो अक्रूरप्पेशलो दक्षो दक्षिणः क्षमिणां वरः दक्षिणः क्षमिणां वरः विद्वत्तमो वीतभयः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो वीरः रक्षणः सन्तो जीवनपर्यवस्थितः जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्रीर् अनन्तरूपोऽनन्तश्रीर् जितमन्युर्भयापहः जितमन्युर्भयापहः चतुरश्रो गभीरात्मा चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीस् अनादिर्भूर्भुवो लक्ष्मीस् सुवीरो रुचिराङ्गदः सुवीरो रुचिराङ्गदः जननो जनजन्मादिर् जननो जनजन्मादिर् भीमो भीमपराक्रमः भीमो भीमपराक्रमः आधारनिलयो धाता आधारनिलयो धाता पुष्पहासप्रजागरः पुष्पहासप्रजागरः ऊर्ध्वगः सत्पथाचारः ऊर्ध्वगः सत्पथाचारः प्राणदप्रणवप्पणः प्राणदप्रणवप्पणः प्रमाणं प्राणनिलयः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः जन्ममृत्युजरातिगः भूर्भुवस्वस्तरुस्तारस् भूर्भुवस्वस्तरुस्तारस् सविता प्रपितामहः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः
यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृद् यज्ञी यज्ञभृद् यज्ञकृद्यज्ञी यज्ञभुग् यज्ञसाधनः यज्ञभुग् यज्ञसाधनः यज्ञान्तकृद् यज्ञगुह्य यज्ञान्तकृद् यज्ञगुह्य मन्नमन्नाद एव च मन्नमन्नाद एव च आत्मयोनिस्वयं जातो आत्मयोनिस्वयं जातो वैखानः सामगायनः वैखानः सामगायनः देवकीनन्दनः स्रष्टा देवकीनन्दनः स्रष्टा क्षितीशपापनाशनः क्षितीशपापनाशनः शङ्खभृन्नन्दकी चक्री शङ्खभृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति सर्वप्रहरणायुध ॐ नम इति वनमाली गदीशार्ङ्गी वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर् श्रीमान्नारायणो विष्णुर् वासुदेवोऽभिरक्षतु वासुदेवोऽभिरक्षतु वनमाली गदीशार्ङ्गी वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर् श्रीमान्नारायणो विष्णुर् वासुदेवोऽभिरक्षतु वासुदेवोऽभिरक्षतु श्रीवासुदेवोऽभिरक्षतु ॐ नम इति श्रीवासुदेवोऽभिरक्षतु ॐ नम इति भीष्म उवाच भीष्म उवाच इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत्
विजयी भवेत्। वैश्यो धनसमृद्धस् स्याच्छूद्रः सुखमवाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात्। कामान् अवाप्नुयात् कामी। प्रजार्थी प्राप्नुयात् प्रजाम्। भक्तिमान् यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्। यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च। अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। रोगार्तो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः। दुर्गान्यतितरत्याशु पुरुषः पुरुषोत्तमम्। स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः। सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेवभक्तानाम् अशुभं विद्यते क्वचित्। जन्म मृत्यु व्याधि भयं नैवोपजायते।
इमं स्तवमधीयानस् श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौः स चन्द्रार्कनक्षत्रा खं दिशो भूर्महो दधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं स यक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानम् एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं
पृथक् भूतान्यनेकशः पृथक् भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितम् पठेद्य इच्छेत् पुरुषस् श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ॐ नम इति न ते यान्ति पराभवम् ॐ नम इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः ॐ नम इति स्तुत एव न संशय ॐ नम इति व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तुत ॐ नम इति श्रीवासुदेव नमोऽस्तुत ॐ नम इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पंडितैर्नित्यं
श्रोतुमिच्छाम्यहं प्रभो श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच ईश्वर उवाच श्रीराम राम रामेति श्रीराम राम रामेति रमे रामे मनोरमे रमे रामे मनोरमे सहस्रनाम तत्तुल्यं सहस्रनाम तत्तुल्यं रामनाम वरानने रामनाम वरानने। श्रीराम नाम वरानन ॐ नम इति श्रीराम नाम वरानन ॐ नम इति। ब्रह्मोवाच ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमः। सहस्रकोटियुगधारिणे ॐ नम इति सहस्रकोटियुगधारिणे ॐ नम इति। संजय उवाच संजय उवाच यत्र योगेश्वर कृष्णो यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो तत्र श्रीर्विजयो ध्रुवा नीतिर्मतिर्मम ध्रुवा नीतिर्मतिर्मम। श्रीभगवानुवाच श्रीभगवानुवाच अनन्याश्चिन्तयन्तो माम् अनन्याश्चिन्तयन्तो माम् ये जनाः पर्युपासते ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय संभवामि युगे युगे। आर्ताविषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः
संकीर्त्य नारायण शब्दमात्रम् संकीर्त्य नारायण शब्दमात्रम् विमुक्तदुःखाः सुखिनो भवन्तु विमुक्तदुःखाः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि नारायणायेति समर्पयामि इति श्री विष्णोर्दिव्यसहस्रनाम स्तोत्रं सम्पूर्णम्। ॐ तत्सत्।